श्रीपादवल्लभ गुरो प्रत्यूषः समजायत शय्यां विहाय भगवन् समाज्ञापय दैनिकम्। उत्तिष्ठोत्तिष्ठ श्रीपाद श्रीवल्लभ जगत्पते धर्मरक्षार्थमुत्तिष्ठ सर्वलोकनमस्कृत। श्रीपूतसुमती देवी गर्भशुक्तिमुक्ता फला राजते पूर्वसन्ध्येयं प्रबुद्धस्व महागुरो। वृक्षाग्रनीडनिलयाश्च खगाळिवर्गाः श्रुत्युत्सवं कृतवतो मधुरैस्वरैश्च। मन्दं प्रवाति पवनः सुमगन्धमेत्य श्रीपादवल्लभ गुरो तव सुप्रभातम्। प्राप्तः प्रभातसमयोऽन्धतमः प्रयातम् प्राचीमुखेरुणरुचा सवितुः प्रकाशः देदीप्यते। गलितकान्तिमुपैति चन्द्रः श्रीपादवल्लभ विभो तव सुप्रभातम्। पुष्पासवं फलरसं वितरन्ति वृक्षाः पद्माकरेषु विकसन्ति च पद्मषण्डाः। गोपाङ्गणेषु दधिमन्थन घोषास्ते श्रीपादवल्लभ गुरो तव सुप्रभातम्। गोदावरी विमलवारिषु गाहनेन पूता द्विजाश्रुतिचयांश्च पठन्त्युषस्सु। तादृक्स्वरानुकरणेन ब्रुवन्ति कीराः श्रीपादवल्लभ गुरो तव सुप्रभातम्। नक्तं नभस्यतितरां तव दिव्यकान्तेः अन्वेषणे च नितरामनवाप्तकामाः। ताराविधुर्गलितकान्तियुताः प्रभाते श्रीपादवल्लभ गुरो तव सुप्रभातम्। नक्तं जलाशयसुमेषु मधुरताः स्वश्रेयोर्धिनस्तव पदाश्रय काङ्क्षया च। तप्त्वा तपःफलमवाप्य परं प्रहृष्टाः गायन्ति सुस्वररवं तव सुप्रभातम्। व्याप्ता दिवाकरकराहि समन्ततश्च गच्छन्ति पाल्यपसवश्चरणाय वन्याम्। तेषां गळेषु निनदः खलु घण्टिकानाम् कर्णोत्सवं वितनुते तव सुप्रभातम्। पापापनोदनपरायण पूर्वसन्ध्या भावत्कदीयसुमुखोज्ज्वल कान्तिपूर्णा देदीप्यते अखिलजगत्प्रतिबोधनाय श्रीपादवल्लभ गुरो तव सुप्रभातम्। आरामपूगमहिरुच्छद पुष्पवर्गात् उद्गम्य रुच्य मधुदिव्यसुगन्धवर्गाः जिह्वाञ्चनासिकपुटं परितोषयन्ति श्रीपादवल्लभ गुरो तव सुप्रभातम्। स्वामिन् समाश्रित समाज रुजापनोदा
दीक्षासुबद्धकरकङ्कण सत्यशीला श्रीपीठिकापुरनिवास सुचारुरूपा श्रीपादवल्लभ गुरो तव सुप्रभातम् त्वन्नाम मन्त्रपठने परिशक्तचित्तम् देवाधिपम् तव हि दिव्यपदाब्जभक्तम् सम्भावनाय परिबोधयितुं च शक्रम् प्रोत्तिष्ठ वल्लभ विभो तव सुप्रभातम् अज्ञानपूरितजगत्परिबोधनाय मानुष्यभावमुपगम्य समागतोऽसि पुल्लाब्जनेत्र जनसेवितपादयुग्मा श्रीपादवल्लभ गुरो तव सुप्रभातम् कालत्रयस्य विपरीतकृतौ समर्थ संसारिणां सकलदुःखनिवारणाच्च सौख्यावह प्रयतने च निबद्धभावा श्रीपादवल्लभ गुरो तव सुप्रभातम् आचार्य भक्त पितृदेव सुछात्रवर्गाः सन्देह विस्मययुताः किल त्वामपृच्छन् तेभ्यः प्रदर्शितमहो तव दिव्यतत्त्वम् श्रीपादवल्लभ गुरो तव सुप्रभातम् श्रीस्मर्तृगामि गुरुदत्त महानुभाव दिव्यावतार शिवशक्ति समन्वितोऽसि भूलोक संकट विनाशक दिव्यमूर्ते श्रीपादवल्लभ गुरो तव सुप्रभातम् श्रीदत्तदेव शरणागतिबोधनाय भक्ताळि निर्मलमनः परितर्पणाय दिव्यावतारमुपगम्य भुवं प्रविष्टः श्रीपादवल्लभ गुरो तव सुप्रभातम् हिंसा प्रवृत्तिमय हेय गुणावलिप्तम् दुर्वृत्तपूर्णकलिकाल मनुष्यजातम् सन्मार्गदर्शन पुरस्सर रक्षणाय च आगम्य बोधितवतस्तव सुप्रभातम् गोदावरी घनतरङ्गमृदङ्गवाद्यैः वीणासुनादकलितैश्च सुवेणुनादैः गायन्त्यनन्तचरितं तव भक्तवृन्दाः श्रीपादवल्लभ गुरो तव सुप्रभातम् सूर्येन्दुभुज बुधवाक्पति शुक्रसौरि स्वर्भानुकेतु परिषत्तव दर्शनार्थम् आगत्य सेवनरता तव मन्दिराग्रे वासं करोति भवता तव सुप्रभातम् भोगो सुवर्णगृहधान्यधनाधिनाथा भक्त्या समस्तविभवान् भवतः सकाशे विन्यस्य तावकपदापचितिं विधातुम् सक्ता भवन्ति भवता तव सुप्रभातम् श्रीरामानन्दवर्यैः
विवृतविविधमोक्षेषु सायुज्ययुक्ताः ये तेषां दर्शनस्पर्शन विभवयुताः सद्गतिं प्राप्नुवन्ति तत्कारुण्य प्रभावः खलु भवति भवत्सत्यसङ्कल्पभावात् दत्तात्रेयावतारा प्रभुवरा जगति भाग्यसम्पत्प्रदातः दिव्यरत्नमणीन्द्र दिव्यरुचिरालङ्कार संशोभितः लोकातीत धगद्धगायित महत्तेजो विराजत्वपुः भक्तानामभयप्रदो भवभयप्रध्वंसनोद्भासितः तं वन्दे च महौजसं सकरुणं श्रीवल्लभं देशिकम् त्रैविध्यात्मकशक्तिरूप भवतः कीर्तिः परा दृश्यते